सर्वयोनिषु कौन्तेय मूर्तयः सम्भवन्ति या तासाम् ब्रह्ममहद्योनिः अहम् बीजप्रदः पिता सर्वयोनिषु कौन्तेया मूर्तयः सम्भवन्ति

्रह्म महद्योनिः तासां ब्रह्म महद्योनिः अहं बीजप्रदः पिता अहं बीजप्रदः पिता सर्वयोनिशुकोन्ते य मूर्तयः सम्भवन्ति याः सर्वयोनिशुकान्ते यूर्तय तासां ब्रह्म महद्योनिरहं बीजं प्रदः पिता सर्वयोनिशुकोऽयमूर्तयः सम्भवन्ति याः तासां ब्रह्म महद्योनिरहं बीजप्रदः पिता सर्वयोनिशुकं ते यमूर्तयः याः तासां ब्रह्ममहद्योनिरहं बीजप्रदः पिता